ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ नवमोऽध्यायः। ब्रह्मोवाच ज्ञातोऽसि मेद्यः सुचिरान् ननु देहभाजां न ज्ञायते भगवतो गतिरिद्यवद्यम् नान्यत्वस्दस्ति भगवन्न वितन्न शुद्धं माया गुणव्यतिकराद्य दुरुर्विभासि रूपं यते तदवबोधरसोदयेन शश्वन्निवृत्ततमसदनुग्रहाय आदौ गृहीतमवतार शतैकबीजं यन्नाभिपद्मभवनादहमासवीरासं नादः परं परम यद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चकां पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनो दर्शितं त उपासकानां तस्मै नमो भगवतेनु विधेम तुभ्यं यो नादृतो नरगभास्मिरतः प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धं जिक्रन्ति कर्णविवरैः श्रुतिवातनीतं भक्त्या गृहीतचरणपरया च तेषां नैपश्यिनादहृदयाम्बुरुकात् स्वपुंसां तावद्भयं द्रविणगेहसुहृन्निमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य सदवग्रह आर्तिमूलम् यावन्न तेऽङ्घ्रिमभयं प्रवृणीत लोकः दैवेन ते कदधियो भवद प्रसङ्गात् सर्वाशुभोपशमनाद्विमुखेन्द्रियाये कुर्वन्ति कामसुगलेशलभाय दीन लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रिद्रिधातुभिरिमा मुहुरर्ध्यमानाः शीतोष्णवातवर्षैरिदते तचाच कामाग्निनाच्युतरुषा च सुदुर्भ्यरेण सम्पश्यदो मन उरुक्रमसीदते मे यावत् पृथक्त्वमिममात्मन इन्द्रियार्थ मायाबलं भगवतो जन ईश पश्येत् तावन्न संसृतिरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिबकं वकति क्रियार्थाम् अह्यापृतार्थकरणानि निशयानां नानामनोरथधिया क्षणभग्ननिद्राकां दैवाहतार्तरजना ऋषयोऽपि देवा युष्मत्प्रसङ्गविमुखा इह ससनन्ति त्वं भावयोगपरिभावितहृत्सरोज आसे सुदेक्षितपदो ननुनाथ पुंसां यद्यद्धियात उरुगाय विभावयन्ति तत्तद्वपु प्रणयसे सदनुग्रहाय नादिप्रसीदति तदोपचितोपचारै आराधितासुरगणैर्हृदि बन्धकामैः यत्सर्वभूतदयदाद सवलभ्ययैको नानाजनेष्वबहितः सुकृतन्दरात्मा पुंसामतो विविधकर्मभिरद्वराधैर्दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव तत्क्रियार्थो धर्मोऽर्पितकहिर्चिद्रियता न यत्र शश्वत्स्वरूपमहसैव निपातभेद मोकाय बोधधिषणाय च नमस्परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदं च कृमेश्वराय यस्यावतार गुणकर्म विडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्म शमलं सहसैव हित्वा संयान्त्यपावृतमृतं तमजं प्रपद्ये यो वा अहं च गिरिशश्च विभुः स्वयं च स्थिर्युद्भव प्रलयके तव आत्ममूलं भित्त्वा त्रिपाद्ववृत एक उरुप्ररोह तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतः कुशले प्रमत्त कर्मण्ययं त्वदुदिते भवदर्चने स्वे यत्सावदस्य बलवानिक जीवदाशां सद्यच्छिन्नत्य निमिषाय नमोऽस्तु तस्मै यस्माद्बिभ्येम्यकमपि द्विपारार्थधिष्ण्या अद्यासिदः सकललोक नमस्कृतं यत् तेऽपि तपो बहुसवो वरुरुत्समान तस्मै नमो भगवते धिमखाय तुभ्यं तिर्यङ् मनुष्य विबुधादिषु जीवयोनि स्वात्मे च यात्मकृत परीप्सराय
रेमे निरस्तरस्थिरप्यवरुद्धदेह तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपगतोऽपि दशार्धवृत्त्यां निद्रामुवाह जडरीकृतलोकयात्रकम् अन्तर्जलेकिकशिपुष्पशरानुकूलां भीमोर्मिमालिनि जनस्य सुखं विवृण्णन् यन्नाभिपद्मभवनादकमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्तभवाय योग निद्रावसान विगसन्नलिदेक्षणाय सोऽयं समस्त जगदां सुहृदेक आत्मा सत्त्वेन यन्मृडयदे भगवान् भगेन तेनैव मे दृशमनुस्पृशताद्यदाहं स्रक्ष्यामि पूर्वददिदं प्रणिदप्रणोऽसौ एष प्रबन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारक तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतो युञ्जीत कर्म शमलं च यदा विहद्विजह्यां नाभिह्रयदाधिक तस्मोभसि यस्य पुंसो विज्ञानशक्तिरकमासमनन्दशक्तेः रूपं विचित्रमिदमस्य विवृण्वदो मे मारीरिशिष्ट निगमस्य गिरां विसर्गः सोऽसावदभ्रगुरुणा भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुकं विजृम्भन् उद्धाय विश्वविजाय च नो विषादं माद्या गिरापनयतात् पुरुषः पुराणः मैत्रेय उवाच स्वसम्भवं निशाम्यैवं तपो विद्या समाधिभिः यावन्मनोवजस्तुत्वा विरराम सखिन्नवद् अथाभिप्रेदमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यधिकराम्भसां लोकसंस्थानविज्ञान आत्मनः परिखिद्यतः तमाकागादया वाचा कश्मलं शमयन्निव श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह तन्मयापादिदं ह्रग्रे यन्मां प्रार्थयदे भवान् भूयस्त्वं तप आतिष्ठ विद्यां चैव मदाश्रयां ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पाप्रवृदान् तद आत्मनि लोके च भक्तियुक्तसमाहितः द्रष्टांसि मां तदं ब्रह्मन् मयि लोकांस्त्वमात्मनः यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रदिच्छक्षीद मां लोको जह्यार्तर्ह्येव कश्मलम् यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेदं पश्यन् स्वाराज्यमृच्छति नानाकर्मविधानेन प्रजा बह्वीसि सृक्षतः नानात्मवसीदत्यसिं मिंस्तदेवर्षियान् मदनुग्रहः ऋषिमाद्यं न बध्नाति पापीयां स्वां रजो गुणः यन्मनोमयि निर्बन्धं प्रजा संसृजतोऽपि ते ज्ञातोऽहं भवदा त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायाम् आत्मा मे दर्शितो बहिः नाळेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्ताङ्गमत्स्तोत्रं मत्कथाभ्युदया गिदं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रं ते लोकानां विजये च यां यदस्तौ शीर्गुणमयं निर्गुणं मानुवर्णयन् यते एतेन पुमा नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्यांशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैरोग्यसमाधिनां राधं निःश्रेयसं पुंसां मत्प्रीतिसत्तत्त्वविद्मिदम् अहात्मात्मानमां दादः प्रेष्टसन् प्रेयसामपि अतो मयि रतिं कुर्यात् देहादिर्यकृते प्रियः सर्ववेदमयेदेनाम् आत्मनात्मात्मयोनिनां प्रजासृज यथा पूर्वं याश्च मय्यनुशेरते मैत्रेय उवाच तस्मा एवं जगत्सृष्टे प्रधानपुरुषेश्वरः व्यजेद्यं स्वेन रूपेण कञ्चना भक्ति तरोददे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरु भगवन् नमस्ते।